सत्संग योग भाग प्रथम। हरि ओम युञ्जानः प्रथमं मनस्तत्त्वाय सविता धियम् अग्निर्ज्योतिर्निचाय्य पृथिव्या अध्यावरत। ॐ युक्त्वाय सविता देवांस्वर्यतो धिया दिवम् बृहज्योतिः कर्क्यतः सविता प्रसुवाति तान्। हरिः ओम प्रहंसा सस्त्रीपलावग्नुमच्छामादस्तं वृखगणायासु अङ्गोष्ठिणं पवमानं सखायो तुर्मरेकं वानं प्रवदन्ति साकम् स योजत उरुगा। हरिः ओम स योजत उरुगायस्य ज्योतिं प्रेता क्रीडन्तं मिमिते न गावः परिणसंकृणुते दिग्मशृङ्गो दिवा हरिर्ददृशे नक्तमृज्रः। केनोपनिषद खंड प्रथम सामवेद यन्मनसा न मनुते येनाहुर्मनोमतं तदेव ब्रह्म त्वं वेद्ये नेदं यदिदमुपासते। खंड द्वितीय इह चेदवेदे तदसत्यमस्ति न चेदिहावेदिन्मति विनष्टिः। भूतेषु भूतेषु विचेत्यधीराः प्रेत्यास्माल्लोकादमृता भवन्ति। कठोपनिषद अध्याय प्रथम द्वितीय वल्ली कृष्ण यजुर्वेद। अशरीरगुं शरीरेष्व नावस्थेष्वस्थितं महान्तं विभुमात्मानं मत्वा धीरो न शोचति। नायमात्मा प्रवचनेन लभ्यो न मेधया न बहुना श्रुतेन। यमेवैष वृणुते तेन लभ्यास्तस्यैष आत्मा विवृणुते तनुगुं स्वाम्। न विरतो दुश्चरितान् न शान्तो न समाहितः न शान्तमानसो वापि प्रज्ञानेन नमाप्नुयात्। अध्याय प्रथम वल्ली तृतीय। उत्तिष्ठत जाग्रत प्राप्य वर्णान् निबोधत क्षुरस्य धारा निश्चिता दुरत्यया दुर्गं पथस्तत् कवयो वदन्ति। अशब्दमस्पर्शमरूपमव्ययं तथा रसं नित्यमगन्धवच्चयत्। अनाद्यनन्तं महतः परं ध्रुवं निच्चायतन्मृत्युमुखात् प्रमुच्यते। अध्याय द्वितीय वल्ली प्रथम। प्राञ्चिखानि व्यतिरणत् स्वयंभोस् तस्मात् परां पश्यति नान्तरात्मन्। कश्चिद्धीरः प्रत्यगात्मान् मैक्षदावृतचक्षुरमृतत्वमिच्छन्। अध्याय द्वितीय वल्ली द्वितीय। वायुर्यथैको भुवनं प्रविष्टो रूपं रूपं प्रतिरूपो बभूव। एकस्तथा सर्वभूतान्तरात्मा रूपं रूपं प्रतिरूपो वैश्च। न तत्र सूर्यो भाति न चन्द्रतारकं नेमा विद्युतो भान्ति कुतोऽयमग्निः। तमेव भान्तमनुभाति सर्वं तस्य भाषा सर्वमिदं विभाति। अध्याय द्वितीय वल्ली तृतीय।
इह चेदसकद्बोद्धुं पराक्शरीरस्य विस्त्रसः ततः सर्गेषु लोकेषु शरीरत्वाय कल्पते। इन्द्रियेभ्यः परं मनो मनसः सत्त्वमुत्तमं सत्त्वादधिमहानात्मा महतो व्यक्तमुत्तमं सत्त्वशब्दात् बुद्धिरिहोच्यते। अव्यक्तात्तु परः पुरुषो व्यापको लिङ्ग एव च यज्ञात्वा मुच्यते जन्तुरमृतत्वं च गच्छति। लिङ्गते गम्यते न तल्लिङ्गं बुद्धयादि। मुण्डकोपनिषद अथर्ववेद मुण्डक द्वितीय खण्ड प्रथम। दिव्यो ह्यमूर्तः पुरुषः सबाह्याभ्यन्तरो ह्यजः अप्राणो ह्यमनः शुभ्रो ह्यक्षरात् परतः परः। एतस्मात् जायते प्राणो मनः सर्वेन्द्रियाणि च खं वायुर्ज्योतिरापः पृथिवी विश्वस्य धारिणी। मुण्डक द्वितीय खण्ड द्वितीय। हिरण्मये परे कोशे विरजं ब्रह्म निष्कलं तच्छुभ्रं ज्योतिषां ज्योतिस्तद्यदात्मविदो विदुः। ब्रह्मैवेदममृतं पुरस्ताद् ब्रह्म पश्चाद् ब्रह्म दक्षिण तश्चोत्तरेण अधश्चोर्ध्वं च प्रसृतं ब्रह्मैवेदं विश्वमिदं वरिष्ठम्। मुण्डक तृतीय खण्ड प्रथम। न चक्षुषा गृह्यते नापि वाचा नान्यैर्देवैस्तपसा कर्मणा वा ज्ञानप्रसादेन विशुद्धसत्त्वस्ततस्तु तं पश्यते निष्कलं ध्यायमानः। मुण्डक तृतीय खण्ड द्वितीय। यथा नद्यः स्यन्दमानाः समुद्रे स्तङ्गच्छन्ति नामरूपे विहाय तथा विद्वान् नामरूपाद् विमुक्तः परात् परं पुरुषमुपैति दिव्यम्। प्रश्नोपनिषद प्रश्न तृतीय अथर्ववेद। आत्मन एष प्राणो जायते यथैषा पुरुषे छाये तस्मिन्ने तदा तदं मनोकृते नायात्यस्मि शरीरे। प्रश्न पंचम। तस्मै स उवाच एतद्वै सत्यकाम परं च ब्रह्म यदोङ्कारः तस्माद् विद्वानेति नैव यतनेनैकतरमन्वेति। प्रश्न षष्ठ। स प्राणमसृजत प्राणाच्छ्रदाङ्खं वायुर्ज्योतिरापः पृथिवीन्द्रियं मनोन्नमन्नादवीर्यं तपो मन्त्राः कर्मलोकालोकेषु च नाम च। ईशावास्योपनिषद शुक्लयजुर्वेद। ॐ ईशावास्यमिदं सर्वं यत्किञ्च जगत्यां जगत् तेन त्यक्तेन विजिता मा गृद्धः कस्य स्विद्धनम्। कुर्वन्नेवेह कर्माणि जीविष्यच्चतगुं समाः एयं त्वयि नान्यथेतोऽस्ति न कर्म लिप्यते नरे तदेजति तन्नयजति तद्दूरे तदवन्तिके तदन्तरस्य सर्वस्य तदु सर्वस्यास्य बाह्यतः अन्धन्तमः प्रविशन्ति ये विद्यामुपासते ततो भूय इव ते तमोय विद्याया उम्रताः। अन्धन्तमः प्रविशन्ति ये सम्भूतिमुपासते ततो भूय इव ते तमोय सम्भूत्या उम्रताः। हिरण्मयेण सत्यस्याभिहितं मुखं तत्त्वं पूषण्णपावृणो सत्यधर्माय दृष्टये। छान्दोग्योपनिषद सामवेद अध्याय तृतीय खण्ड त्रयोदश। अथ यदतः परो दिवो ज्योतिर्दीप्यते विश्वतः पृष्ठेषु सर्वतः पृष्ठेष्वनुत्तमेषु लोकेष्विदं वाव तद्यदिदमस्मिन्नन्तः पुरुषे ज्योतिस्तस्यैषा दृष्टिः।
यत्र तदस्मि शरीरे सगुं स्पर्शेनोष्णीमानं विजानाति तस्यैषा श्रुतिर्यत्र तत्करणावपि गृह्य निनदमिव नदथुरिवाग्निरिव ज्वलत उपसृणोति तदेतदृष्टं च श्रुतं चेत्युपासीत चक्षुष्यः श्रुतो भवति य एवं वेद य एवं वेद। अध्याय चतुर्थ खंड पंचदश। य एषोक्षिणे पुरुषो दृश्यत एष आत्मेति होवाचैतदमृतमभयमेतद्ब्रह्मेति तद्यद्यप्यस्मिन् सर्पिर्वोदकं वा सिञ्चति वर्तमनि एव गच्छति। मुक्तिकोपनिषद शुक्ल यजुर्वेद अध्याय प्रथम। चतुर्विधा तु या मुक्तिर्मधुपासनया भवेत् इयं कैवल्यमुक्तिस्तु केनोपायेन सिद्ध्यति माण्डुक्यमेकमेवालं मुमुक्षूणां विमुक्तये। तथाप्यसिद्धं चेत् ज्ञानं दशोपनिषदं पठ तथापि दृढता नो चेत् विज्ञानस्यैजनासुत द्वात्रिंः साख्योपनिषदं समभ्यस्य निवर्तय विदेह मुक्ता विच्छा चेदष्टोत्तरशतं पठ। स होवाच श्रीरामः एतरेय कौशितकीनादविन्द्वात्मप्रबोध निर्वाणमुद्गलाक्षमालिका त्रिपुरा सौभाग्यवह वृच्छना मृग्वेदगतानां दशसङ्ख्याकानामुपनिषदाम् ईशावास्य विहितारण्यक जवाल हंस परमहंस सुबाल मंत्रिका निरालंब त्रिशिखा ब्राह्मण मंडल ब्राह्मणाद्वय तारक पिंगल भिक्षु तुर्यातीताध्यात्म तारसार याज्ञवल्क्य साठ्यायनी मुक्तिकानां शुक्ल आयुर्वेद गतानाम् एकोनविंशति संख्याकानामुपनिषदाम् कठवल्ली तिरीयक ब्रह्म कैवल्य श्वेतास्वतर गर्भ नारायणामृत विन्द्वमृतनाद कालाग्निरुद्र छुरिका सर्वसार सुकरस्य तेजो बिंदु ध्यान बिंदु ब्रह्म विद्या योग तत्व दक्षिणामूर्ति स्कंद शारीरक योग शिखैकाक्षराक्ष्य वधूत कठरुद्र हृदय योग कुंडलिनी पंचब्रह्म प्राणाग्निहोत्र वराह कलिसंतरण सरस्वती रहस्यानां कृष्ण युर्वेद गतानां द्वात्रिंशत् संख्याकानामुपनिषदाम् केन छान्दज्ञारूणि मैत्रायणी मैत्रेयी वज्रसूचिका योगचूडामणि वासुदेव महत्संन्यासा व्यक्तमुण्डिका सावित्री रुद्राक्ष जावालदर्शन जावालीनां सामवेदगतानां षोडश संख्याकानामुपनिषदाम्। प्रश्न मुण्डक माण्डुक्याथर्वशिरोथर्वशिखा बृहज्जावाल नृसिंहतापनी नारद परिव्राजक सीतासरभ महानारायण राम रहस्य रामतापनी शाण्डिल्य परमहंस परिव्राजकान्नपूर्णा सूर्यात्म पाशुपत परब्रह्म त्रिपुरातपन देवी भावना भस्म जावाल गणपति महावाक्य गोपाल तपन कृष्ण हयग्रीव दत्तात्रेय गारुडा नाम थर्व वेद गतानामेकामेकत्रिंशत् संख्याकानामुपनिषदाम्। श्रीराम उवाच ऋग्वेदादिविभागेन वेदाश्चत्वारः ईरिताः तेषां शाखायनेकाः स्युस्तासूपनिषदस्तथा ऋग्वेदस्य तु शाखाः स्युरेकविंशतिसंख्यकाः नवाधिकशतं शाखा यजुषो मारुतात्मजः सहस्रसंख्यया जाताः शाखाः साम्नः परन्तप अथर्वणस्य शाखाः स्युः 50 वेदतो हरे एकैकस्यास्तु शाखाया एकैकोपनिषन्मता सर्वोपनिषदां मध्ये सारमष्टोत्तरं शतम्
दया समुद्रम सद्गुरुं विधिवदुपसंगम्योपहार पाणयोष्टोत्तर शतोपनिषदं विधिवदधीत्य श्रवण मनन निदिध्यासनानि नैरन्तर्येण कृत्वा प्रारब्धक्षयाद् देहत्रयभङ्गं प्राप्योपाधि विनिर्मुक्त घटाकाशवत् परिपूर्णता विदेह मुक्तिः सैव कैवल्यमुक्तिरिति। अतः सर्वेषां कैवल्यमुक्तिर्ज्ञानमात्रेणोक्ता न कर्म सांख्य योगोपासनादिभिरित्युपनिषत्। अध्याय द्वितीय। स उवाच श्रीरामः पुरुषस्य कर्तृत्व भोक्तृत्व सुख दुःखादिलक्षणश्चित्तधर्मः क्लेशरूपत्वाद् बन्धो भवति तन्निरोधनं जीवन्मुक्तिः उपाधि विनिर्मुक्त घटाकाशवत् प्रारब्धक्षयाद् विदेहमुक्तिः जीवन्मुक्ति विदेहमुक्तयोरष्टोत्तरशतोपनिषदः प्रमाणम्। कर्तृत्वादि दुःखनिवृत्ति द्वारा नित्यानन्दावाप्तिः प्रयोजनं भवति तत्पुरुष प्रयत्न साध्यं भवति यथा पुत्रकामेष्टि न पुत्रं वाणिज्यादिना वित्तं ज्योतिष्टोमेन स्वर्गं तथा पुरुष प्रयत्न साध्य वेदांत श्रवणादि जनित समाधिना जीवन्मुक्त्यादि लाभो भवति। द्वे बीजे चित्तवृक्षस्य प्राणस्पन्दन वासने एकस्मिंश्च तयोः क्षीणे क्षिप्रं द्वेऽपि नश्यतः आवासनत्वाद् सततं यदा न मनुते मनः अमनस्ता तदुदेदे परमोपासमप्रदा एकतत्त्वदृढाभ्यासात् यावन्न विजितं मनः प्रक्षीणचित्तदर्पस्य निगृहीतेन्द्रियद्विषः पद्मिन्य इव हेमन्ते क्षीयन्ते भोगवासनाः उपविश्योपविश्येकां चिन्तकेन मुहुर्मुहुः न शक्यते मनोजेतुं विना युक्तिमनिन्दिताम् अंकुशेन विना मत्तो यथा दुष्टमतङ्गजः अध्यात्मविद्याधिगमः साधुसङ्गतिरेव च वासनासम्परित्यागः प्राणस्पन्दनिरोधनम् एतास्तायुक्तयः पुष्टाः सन्ति चित्तजये किल सतिषु युक्तिष्वेतासु हठान्नियमयन्ति ये चेतसो दीपमुत्सृज्य विचिन्वन्ति तमोहि जनैः विमूढाः कर्तुमुद्युक्ता ये हठाच्चेतसो जयं ते निबध्नन्ति नागेन्द्र मूनमत्तं विसतन्तुभिः चित्तैकाग्र्याद् यतो ज्ञान मुक्तं समुपजायते तत्साधनो मतध्यानं यथा वधूपदिश्यते ब्रह्माकार मनोवृत्ति प्रवाहोऽहङ्कृतिं विना संप्रज्ञात समाधिः स्यात् ध्यानाभ्यास प्रकर्षतः प्रशान्तवृत्तिकं चित्तं परमानन्ददायकम् असंप्रज्ञातनामायं समाधिर्योगिनां प्रियः प्रभाशून्यं मनः शून्यं बुद्धिः शून्यं चिदात्मकम् अतद्व्यावृत्तिरूपोऽसौ समाधिर्मुनिभावितः ऊर्ध्वपूर्णमधः पूर्णं मध्यपूर्णं शिवात्मकं साक्षात् विधिमुखो ह्येष समाधिः पारमार्थिकः बहुशास्त्रकथाकन्थारो मन्थेन वृथैव किम् अन्वेष्टव्यं प्रयत्नेन मारुते ज्योतिरान्तरम् दर्शनादर्शने हित्वा स्वयं केवलरूपतः य आस्ते कपिशार्दूल ब्रह्म स ब्रह्मवित् स्वयम् अधीत्य चतुरो वेदान् सर्वशास्त्राण्यनेकशः ब्रह्मतत्त्वं न जानाति दर्विपाकरसंयता बद्धो हि वासनाबद्धो मोक्षः स्याद् वासनाक्षयः वासनां सम्परित्यज्य मोक्षार्थित्वमपि त्यज अशब्दमस्पर्शमरूपमव्ययं तथा रसं नित्यमगन्धवच्चयत् अनामगोत्रं मम रूपमीदृशं भजस्व नित्यं पवनात्मजार्तिहन्। ब्रह्मोपनिषद कृष्ण युर्वेद जाग्रत स्वप्ने तथा जीवो गच्छत्यागच्छते पुनः नेत्रस्थं जाग्रतं विद्यात् कंठे स्वप्नं समाविशेत् सुषुप्तं हृदयस्थं तु तुर्यं मूर्धनि संस्थितं नादबिन्दुपनिषद ऋग्वेद ब्रह्म प्रणवसन्धानं नादो ज्योतिर्मयः शिवः स्वयमाविर्भवेदात्मा मेघापाये सुमानिव सिद्धासने स्थितो योगी मुद्रां सन्धाय वैष्णवीं
श्रृणु याद दक्षिणे कर्णे नादमन्तर्गतं सदा अभ्यस्यमानुनादोऽयं बाह्यमावृणुते ध्वनिः पक्षाद्विपक्षमखिलं जित्वा तुर्यपदं व्रजेत् श्रूयते प्रथमाभ्यासे नादो नानाविधो महान् वर्धमाने तथाभ्यासे श्रूयते सूक्ष्मतः आदौ जलधिजीमूत भेरी निर्झर संभवः मध्ये मर्दल शब्दाभो घण्टाकालजस्तथा अन्ते तु किङ्गणे वंश वीणाभ्रमरनिस्वनः इति नानाविधा नादाः श्रूयन्ते सूक्ष्मतः महति श्रूयमाने तु महाभीर्यादिकध्वनौ तत्र सूक्ष्मतरं नादमेव परामृशेत् घनमुत्सृज्य वा सूक्ष्ममुत्सृज्य वा घने रममाणमपि क्षिप्तं मनो नान्यत्र जालयेत् यत्र कुत्रापि वा नादे लगति प्रथमं मनः तत्र स्थिरीभूत्वा तेन सार्धं विलीयते विस्मृत्य सकलं बाह्यं नादे दुग्धाम्भुवन्मनः एकीभूयाथ सहसा चिदाकाशे विलीयते उदासीनस्ततो भूत्वा सदाभ्यासेन संयमी उन्मनीकारकं सद्यो नादमेवावधारयेत् सर्वचिन्तां समुत्सृज्य सर्वचेष्टाविवर्जितः नादमेवानुसन्दध्यान् नादे चित्तं विलीयते मकरन्दं पीवन् भृङ्गो गन्धान्नापेक्षते यथा नादासक्तं सदा चित्तं विषयं न हि काङ्क्षति बद्धः सुनादगन्धेन सद्यः सन्त्यक्तचापलः नादग्रहणतश्चित्तमन्तरङ्गभुजङ्गमः विस्मृत्य विश्वमेकाग्रः कुत्रचिन्न हि धावति मनोमत्त गजेन्द्रस्य विषयोद्यानजारिणः नियामनसमर्थोऽयं निनादो निश्रिताङ्कुशः नादोऽन्तरङ्गसारङ्गवन्दने वागुरायते अन्तरङ्गसमुद्रस्य रोदे वेलायतेऽपि वा ब्रह्म प्रणव संलग्न नादो ज्योतिर्मयात्मकः मनस्तत्र लयं याति तद्विष्णोः परमं पदं तावदाकाशसङ्कल्पो यावच्छब्दः प्रवर्तते निःशब्दं तत्परं ब्रह्म ब्रह्मात्मा समीयते नादो यावन्मनस्तावन् नादान्तेऽपि मनोन्मनि सशब्दश्चाक्षरे क्षीणे निःशब्दं परमं पदम् सदा नादानुसन्धानात् संक्षीणा वासना तु या निरञ्जने विलीयेते मनोवायु न संशयः नादकोटिसहस्राणि बिन्दुकोटिशतानि च सर्वे तत्र लयं यान्ति ब्रह्म प्रणवनादके सर्वावस्था विनिर्मुक्तः सर्वचिन्ताविवर्जितः मृतवत्तिष्ठते योगी स मुक्तो नात्र संशयः शङ्खदुन्दुभिनादं च न शृणोति कदाचन काष्ठवज्जायते देह उन्मन्यावस्थया ध्रुवं न जानाति सशीतोष्णं न दुःखं न सुखं तथा न मानं नावमानं च संत्यक्त्वा तु समाधिना अवस्थात्रयमन्वेति न चित्तं योगिनः सदा जाग्रन्निद्रा विनिर्मुक्तः स्वरूपावस्थितामियात् दृष्टिः स्थिरा यस्य विना सदृश्यं वायुः स्थिरो यस्य विना प्रयत्नं चित्तं स्थिरं यस्य विना अवलम्बं स ब्रह्मतारान्तरनादरूपः ध्यानबिन्दूपनिषद् सामवेद यदि शैलसमं पापं विस्तीर्णं बहुयोजनं विद्यते ध्यानयोगेन नान्यो भेदः कदाचन बीजाक्षरं परं बिन्दुं नादं तस्योपरि स्थितं सशब्दं चाक्षरे क्षीणे निःशब्दं परमं पदम् अनाहतं तु यच्छब्दं तस्य शब्दस्य यत्परं तत्परं विन्दते यस्तु स्वयोगी छिन्न संशयः वालाग्रशतसाहस्रं तस्य भागस्य भागिनः तस्य भागस्य भागार्धं तत्क्षयेतु निरञ्जनम् अकारः पीतवर्णः स्यात् रजोगुण उदीरितः उकारः सात्विकः शुक्लो मकारः कृष्णतामसः तैलधारामिवाच्छिन्नं दीर्घघण्टानिनादवत् बिन्दुनादकलातीतं यस्तं वेद स वेदवित् स्वात्मानं पुरुषं पश्येन् मनस्तत्र लयं गतं रत्नानि ज्योत्स्निनादं तु बिन्दुमाहेश्वरं पदं य एवं वेद पुरुषः स कैवल्यं समश्नुत इत्युपनिषत्
शाण्डिल्योपनिषद अथर्ववेद अध्याय प्रथम। विद्वान् समग्रीवस्त्रो नासाग्रदृग्भ्रूमध्ये शशभृद्बिम्बं पश्यन्नेत्राभ्याममृतं पिबेत्। यथा सिंहो गजो व्याघ्रो भवेद्वश्यः शनैः शनैः तथैव सेवितो वायो रण्यथा हन्ति साधकम्। द्वादशाङ्गुलपर्यन्ते नासाग्रे विमलेम्बरे संविदृशि प्रशाम्यन्त्यां प्राणस्पन्दो निरुध्यते। भ्रूमध्ये तारकालोक शान्तावन्तमुपागते चेतनैकतने बद्धे प्राणस्पन्दो निरुध्यते। चिरकालं हृदयेकान्त व्योम संवेदनन्मुने आवासनमनोध्यानात् प्राणस्पन्दो निरुध्यते। तारसंयमात् सकलविषयज्ञानं भवति। कायाकाश संयमदाकाशगमनम्। अध्याय द्वितीय। अथ शाण्डिल्यो वै ब्रह्मऋषिश्चतुर्षु वेदेषु ब्रह्मविद्यामलभमानः किं नामेत्यधर्वाणं भगवन्तमुपसन्नः पप्रच्छादि भगवन् ब्रह्मविद्यां येन श्रेयो वाप्स्यामीति। स होवाचाथर्वा शाण्डिल्य सत्यं विज्ञानमनन्तं ब्रह्म यस्मिन्निदमोतं च प्रोतं च यस्मिन्निदं सं च विचैति सर्वं यस्मिन् विज्ञाते सर्वमिदं विज्ञातं भवति। तदपाणिपादमचक्षुः श्रोत्रमजीवमशरीरमग्राह्यमनिर्देश्यं यतो वाचो निवर्तन्ते अप्राप्य मनसा सह। वराहोपनिषद कृष्ण यजुर्वेद अध्याय द्वितीय। दुर्लभो विषय त्यागो दुर्लभं तत्त्वदर्शनं दुर्लभा सहजावस्था सद्गुरोः करुणां विना। इन्द्रियाणां मनोनाथो मनोनाथस्तु मारुतः मारुतश्च लयो नाथस्तन्नाथं लयमाश्रयः। पुंखानुपुंख विषयक्षणतत्परोऽपि ब्रह्मावलोकनधियं न जहाति योगी। सङ्गीतताललयवाद्यवसङ्गतापि मौलिस्थ कुम्भपरिरक्षणधिर्नटीव। सर्वचिन्तां परित्यज्य सावधानेन चेतसा नाद एवानुसन्धेयो योगसाम्राज्यमिच्छता। अध्याय चतुर्थ। शुकश्च वामदेवस्य द्वे श्रीति देवनिर्मिते शुकोऽभ्यङ्गमः प्रोक्तो वामदेव पिपीलिका। अध्याय पंचम। पंचभूतात्मको देहः पंचमण्डलपूरितः। मंडल ब्राह्मणोपनिषद शुक्लयुर्वेद ब्राह्मणं प्रथम। निद्राभयसरीसृपं हिंसादितरङ्गं तृष्णावर्तं दारपङ्कं संसारवार्धितर्तुं सूक्ष्ममार्गमवलम्ब्य सत्त्वादिगुणानतिक्रम्य तारकमवलोकयेत्। भ्रूमध्ये सच्चिदानन्दतेजः कूटरूपं तारकं ब्रह्म ब्राह्मणं द्वितीय। तन्मध्ये जगल्लीनं तन्नादबिन्दुकलातीतमखण्डमण्डलं तत्सगुणनिर्गुणस्वरूपं तद्वेत्ता विमुक्तः। आदावग्निमण्डलं तदुपरि सूर्यमण्डलं तन्मध्ये सुधाचन्द्रमण्डलं तन्मध्ये खण्डब्रह्मतेजोमण्डलं तद्विद्युल्लेखावत् शुक्लभास्वरं तदेव शाम्भविलक्षणं तद्दर्शने तिस्रो मूर्तयः अमाप्रतिपत्पूर्णिमा चेति निमीलितदर्शनममा दृष्टिः अर्धोन्मीलितं प्रतिपत् सर्वोन्मीलनं पूर्णिमा भवति। तल्लक्ष्यं नासाग्रं तदभ्यासान् मनः स्थैर्यं ततो वायुस्थैर्यं तच्च नानि आदौ तारकवद्दृश्यते। ततो वज्रदर्पणं ततो उपरि पूर्णचन्द्रमण्डलं ततो नवरत्नप्रभामण्डलं ततो मध्यानर्कमण्डलं ततो वह्निशिखामण्डलं क्रमादृश्यते। तदा पश्चिमाभिमुखप्रकाश स्फटिक धूम्र बिन्दुनाद कलानक्षत्र खद्योतदीपनेत्र सुवर्ण नवरत्नादि प्रभा दृश्यन्ते तदेव प्रणवस्वरूपम्। पंचावस्थाः जाग्रत् स्वप्न सुषुप्ति तुर्य तुर्यातीताः सर्वपरिपूर्ण तुर्यातीत ब्रह्मभूतो योगी भवति। ब्राह्मणं चतुर्थ। आकाशं पराकाशं महाकाशं सूर्याकाशं परमाकाशमिति पंच भवन्ति। बाह्याभ्यन्तरमन्धकारमयमाकाशं
स बाह्यस्याभ्यन्तरे कालानलसदृशं पराकाशं स बाह्याभ्यन्तरे परिमितद्युतिनिभं तत्त्वं महाकाशं स बाह्याभ्यन्तरे सूर्यनिभं सूर्याकाशम् अनिर्वचनीयज्योतिः सर्वव्यापकं निरतिशयानन्दलक्षणं परमाकाशं ब्राह्मणं पंचम अनाहतस्य शब्दस्य तस्य शब्दस्य यो ध्वनिः ध्वनिरन्तर्गतं ज्योतिरन्तर्गतं मनः ब्रह्मविन्दुपनिषद् शब्दाक्षरं परं ब्रह्म यस्मिन् क्षीणे यदक्षरं तद्विद्वानक्षरं ध्यायेत् यदिच्छेत् शान्तिमात्मनः द्वे विद्ये वेदितव्ये तु शब्द ब्रह्म परं च यत् शब्द ब्रह्मणे निष्णातः परं ब्रह्मादि गच्छति। श्वेताश्वतरोपनिषद कृष्णयजुर्वेद अध्याय प्रथम उद्गीतमेतत् परं तु ब्रह्म तस्मिन् त्रयं सुप्रतिष्ठाक्षरं च अत्रान्तरं ब्रह्मविदो विदित्वा लीना ब्रह्मणि तत्परायो निमुक्ताः। मैत्रायण्युपनिषद सामवेद पंचम प्रपाठक द्वे वाव ब्रह्मणो रूपे मूर्तं चाथ यन्मूर्तं तदसत्यं यदमूर्तं तत्सत्यं तद्ब्रह्म। मैत्रेयोपनिषद सामवेद अध्याय द्वितीय मृता मोहमयी माता जातो बोधमयः सुतः सूतकद्वय सम्प्राप्तो कथं सन्ध्यामुपास्महे हृदाकाशे चिदादित्यः सदा भासति भासति नास्तमेति न चोदेति कथं सन्ध्यामुपास्महे एकमेवाद्वितीयं यद् गुरुर्वाक्येन निश्चितम् एतदेकान्तमित्युक्तं न मठो न वनान्तरम् असंशयवतां मुक्तिः संशयाविष्टचेतसां न मुक्तिर्जन्म जन्मान्ते तस्माद् विश्वासमाप्नुयात् कर्मत्यागान्न संन्यासो न प्रयस्वोच्चारणेन तु सन्धो जीवात्मनोरैक्यं संन्यास परिकीर्तितः वमनाहारवद्यस्य भाति सर्वेषणादिषु तस्याधिकारः संन्यासे त्यक्तदेहाभिमानिनः यदा मनसि वैराग्यं जातं सर्वेषु वस्तुषु तदैव संन्यसेद् विद्वा नन्यथा पतितो भवेत् द्रव्यार्थमन्नवस्त्रार्थं यः प्रतिष्ठार्थमेव वा संन्यसेदुभयभ्रष्टः स्वमुक्तिं नाप्तुमर्हति। उत्तमा तत्त्वचिन्तैव मध्यमं शास्त्रचिन्तनम् अधमा मन्त्रचिन्ता च तीर्थभ्रान्त्यधमाधमा पाषाणलोहमणिमृन्मयविग्रहेषु पूजा पुनर्जननभोगकरी मुमुक्षुः तस्माद् यतिः स्वहृदयार्चनमेव कुर्याद् बाह्यार्चनं परिहरेद पुनर्भवाय। अध्याय तृतीय द्वैताद्वैतविहीनोऽस्मि भावाभावविहीनोऽस्मि देहादिरहितोऽस्म्यहं चित्तादि सर्वहीनोऽस्मि परमोऽस्मि परात्परः सर्वतीर्थस्वरूपोऽस्मि अन्तरादन्तरोऽस्म्यहं देशकालविमुक्तोऽस्मि सत्यासत्यादिहीनोऽस्मि गन्तव्यदेशहीनोऽस्मि गमनादिविवर्जितः। छुरिकोपनिषद कृष्णयजुर्वेद ईडा तिष्ठति वामेन पिङ्गला दक्षिणेन च तयोर्मध्ये वरं यस्थानं यस्तं वेद स वेदवित्। तेजोबिन्दुपनिषद कृष्णयजुर्वेद अध्याय प्रथम तेजोबिन्दो परं ध्यानं विश्वात्महृदये संस्थितम्। अध्याय चतुर्थ नामरूपविहीनात्मा परसंवित् सुखात्मकः तुर्यातीतरूपात्मा शुभाशुभविवर्जितः। योगतत्त्वोपनिषद कृष्णयजुर्वेद नानामार्गैस्तु दुष्प्रापं कैवल्यं परमं पदं पतिताः शास्त्रजालेषु प्रज्ञयातेन मोहिताः अनिर्वाच्यं पदं वक्तुं न शक्यं तैः सुरैरपि स्वात्मप्रकाशरूपं तत् किं शास्त्रेण प्रकाश्यते। योगहीनं कथं ज्ञानं मोक्षदं भवति ध्रुवं योगो हि ज्ञानहीनस्तु न क्षमो मोक्षकर्मणि तस्मात् ज्ञानं च योगं च मुमुक्षुर्दृढमभ्यस्येत्। प्रातः स्नानोपवासादि कायक्लेशांश्च वर्जयेत् न दर्शयेत् स्वसामर्थ्यं यस्य कस्यापि योगिराट् सगुणध्यानमेतत्स्या दणिमादिगुणप्रदं निर्गुणध्यानयुक्तस्य समाधिश्च ततो भवेत्। त्रिपाद विभूति महानारायणोपनिषद
शान्तो दान्तोऽति विरक्तः सुशुद्धो गुरुभक्तस्तपोनिष्ठः शिष्यो ब्रह्मनिष्ठं गुरुमासाद्य प्रदक्षिणपूर्वकं दण्डवत् प्रणम्य प्राञ्जलिर्भूत्वा विनयेनोपसंगम्य भगवन् गुरो मे परमतत्त्वरहस्यं विविच्य वक्तव्यमिति। महोपनिषदध्याय तृतीय भारो विवेकिनः शास्त्रं भारो ज्ञानं च रागिणः असन्तस्य मनोभारो भारो नात्मविदो वपुः। अध्याय चतुर्थ मोक्षद्वारे द्वारपालाश्चत्वारः परिकीर्तिताः। श्रमो विचारः सन्तोषश्चतुर्थः साधु संगमः। दुर्लभो विषयत्यागो दुर्लभं तत्त्वदर्शनं दुर्लभा सदावस्था सद्गुरोः करुणां विना विद्यते हृदयग्रन्थिश्छिद्यन्ते सर्वसंशयाः क्षीयन्ते चास्य कर्माणि तस्मिन् दृष्टे परावरे। अध्याय पंचम शास्त्र सज्जन संपर्क वैराग्याभ्यास पूर्वकं सदाचार प्रवृत्तिर्या प्रोच्यते सा विचारणा। अध्याय षष्ठ सर्वं त्यक्त्वा मनः पीत्वा योषि शोषि स्थिरो भव। शारीरकोपनिषद कृष्णयजुर्वेद ज्ञानेन्द्रिय कर्मेन्द्रियान्तःकरण चतुष्टयं चतुर्दश करणयुक्तं जाग्रत् अंतःकरण चतुष्टयैरेव संयुक्तः स्वप्नः चित्तैककरणा सुषुप्तिः केवल जीवयुक्तमेव तुरीयमिति। योगशिखोपनिषद कृष्णयजुर्वेद अध्याय प्रथम योगहीनं कथं ज्ञानं मोक्षदं भवतीह भोः योगोऽपि ज्ञानहीनस्तो न क्षमो मोक्षकर्मणि तस्मात् ज्ञानं च योगं च मुमुक्षुर्दृढमभ्यसेत्। देहावसानसमये चित्ते यद् यद् विभावयेत् तत्तदेव भवेज्जीव इत्येव जन्मकारणं। पिण्डपातेन या मुक्तिः सा मुक्तिर्न तु मन्यते। देहे ब्रह्मत्वमायाते जलानां सैन्धवं यथा अनन्यतां यदा याति तदा मुक्तः स उच्यते। बिन्दुनादमहालिङ्गं शिवशक्तिनिकेतनं देहं शिवालयं प्रोक्तं सिद्धिदं सर्वदेहिनां। नादरूपं भ्रुवोर्मध्ये मनसो मण्डलं विदुः। अध्याय द्वितीय एतत् पीठमिति प्रोक्तं नादलिङ्गं चिदात्मकं तस्य विज्ञानमात्रेण जीवन्मुक्तो भवेज्जनः। आधारशक्तिरव्यक्ता यया विश्वं प्रवर्तते सूक्ष्माभाबिन्दुरूपेण पीठरूपेण वर्तते। बिन्दुपीठं विनिर्भिद्य नादलिङ्गमुपस्थितम्। गुरूपदेशमार्गेण सहसैव प्रकाशते स्थूलं सूक्ष्मं परं चेति त्रिविधं ब्रह्मणो वपुः। पञ्चब्रह्ममयं रूपं स्थूलं वैराजमुच्यते। हिरण्यगर्भं सूक्ष्मं तु नादं बीजत्रयात्मकं परं ब्रह्म परं सत्यं सच्चिदानन्दलक्षणम् अप्रमेयमनिर्देश्यमवाङ् मनसगोचरं शुद्धं सूक्ष्मं निराकारं निर्विकारं निरञ्जनम् अनन्तमपरिच्छेद्य मनुपमनामयम् आत्ममन्त्र सदाभ्यासात् परतत्त्वं प्रकाशते। तदभिव्यक्तिचिह्नानि सिद्धिद्वाराणि मे शृणु। दीपज्वालेन्दुखद्योत विद्युन्नक्षत्रभास्वराः दृश्यन्ते सूक्ष्मरूपेण सदा युक्तस्य योगिनः। नास्ति नादात् परो मन्त्रो न देवः स्वात्मनः परः नानुसन्देहे परा पूजा न हि तृप्तेः परं सुखं यस्य देवे परा भक्तिर्यथा देवे तथा गुरो। अध्याय तृतीय अक्षरं परमो नादः शब्द ब्रह्मेति कथ्यते। अशब्दमस्पर्शमरूपमचक्षुः श्रोत्रनामकं ज्योतिषामपि तज्ज्योतिस्तमः पारे प्रतिष्ठितम्। अध्याय पंचम बिन्दुनादमहालिङ्गं विष्णुलक्ष्मीनिकेतनं देहं विष्णुवालियं प्रोक्तं सिद्धिदं सर्वदेहिनां। विद्यते हृदयग्रन्थिश्छिद्यन्ते सर्वसंशयाः क्षीयन्ते चास्य कर्माणि तस्मिन् दृष्टे परावरे। नादे मनोलयं ब्रह्मं दूरश्रवणकारणं बिन्दौ मनोलयं कृत्वा दूरदर्शनमाप्नुयात्। गुरुर्ब्रह्मा गुरुर्विष्णुर्गुरुर्देवः सदाशिवः न गुरुरधिकः कश्चिन् त्रिषु लोकेषु विद्यते। दिव्यज्ञानोपदेष्टारं देशिकं परमेश्वरं पूजयेत् परया भक्त्या तस्य ज्ञानफलं भवेत्।
यथा गुरुस्तथैवेशो यथैवेशस्तथा गुरुः पूजनीयो महाभक्त्या न भेदो विद्यते नयोः। अध्याय षष्ठ। एकोत्तरं नाडीशतं तासां मध्ये परा स्मृता सुष्मना तु परे लीना विरजा ब्रह्मरूपिणे। ईडा तिष्ठति वामेन पिङ्गला दक्षिणेन तु तयोर्मध्ये परं स्थानं यस्तद्वेद स वेदवित्। अनाहतस्य शब्दस्य तस्य शब्दस्य यो ध्वनिः ध्वनिरन्तर्गतं ज्योतिषोऽन्तर्गतं मनः। केचिद् वदन्ति च आधारं सुषुम्ना च सरस्वती आधार चक्रमहसा विद्युत्पुञ्जसमप्रभा तदा मुक्तिर्न सन्देहो यदि तुष्टः स्वयं गुरुः। वामदक्षे निरुन्धन्ति प्रविशन्ति सुषुम्नया ब्रह्मरन्ध्रं प्रविश्यान्तस्ते यान्ति परमां गतिं। सुषुम्नायां प्रवेशेन चन्द्रसूर्यौ लयं गतौ। सुषुम्नायां यदा योगी क्षणैकमपि तिष्ठति सुषुम्नायां यदा योगी क्षणार्धमपि तिष्ठति। सुषुम्नायां यदा योगी सुलग्नो लवणाम्बुवत्। सुषुम्नायां यदा योगी लीयते क्षीरनीरवत्। विद्यते च तदा ग्रन्थिश्छिद्यन्ते सर्वसंशयाः। क्षीयन्ते परमाकाशे ते यान्ति परमां गतिं। गंगायां सागरे स्नात्वा नत्वा च मणिकर्णिकां मध्यनाडी विचारस्य कलङ्नारन्ति षोडशीम्। अश्वमेधसहस्राणि वाजपेयशतानि च सुषुम्ना ध्यानयोगस्य कलङ्नारन्ति षोडशीम्। सुषुम्नायां सदा गोष्ठिं यः कश्चित् कुरुते नरः समुक्तेः सर्वपापेभ्यो निःश्रेयसमावाप्नुयात्। सुषुम्नैव परं तीर्थं सुषुम्नैव परो जपः सुषुम्नैव परं ध्यानं सुषुम्नैव परा गतिः। अनेके यज्ञदानानि व्रतानि नियमास्तथा सुषुम्ना ध्यानलेशस्य कलङ्नारन्ति षोडशीम्। मायाशक्तिर्ललाटाग्र भागे व्योमाम्बुजे तथा नादरूपा पराशक्तिर्ललाटस्य तु मध्यमे भागे बिन्दुमयी शक्तिर्ललाटस्यापरांशके। बिन्दुमध्ये च जीवात्मा सूक्ष्मरूपेण वर्तते। सदा नादानुसन्धानात् संक्षीणा वासना भवेत्। निरञ्जने विलीयेत मरुन्मनसि पद्मज। करन्धारं गुरुं प्राप्य तद्वाक्यं प्लववदृढम्। अभ्यासवासनाशक्त्या तरन्ति भवसागरम्। श्रीजावालदर्शनोपनिषद सामवेद खण्ड प्रथम। ज्ञानशौचं परित्यज्य बाह्येयो रमते नरः स मूढः काञ्चनं त्यक्त्वा लोष्टं गृह्णाति सुव्रत। खण्ड द्वितीय। तपः सन्तोषमास्तिक्यं दानमीश्वरपूजनं सिद्धान्तश्रवणं चैव ह्रीर्मतिश्च जपोव्रतम्। खण्ड चतुर्थ। चित्तमन्तर्गतं दुष्टं तीर्थस्नानैर्न शुध्यति सतसोऽपि जलैर्धौतं सुराभाण्डमिवाशुचि। तीर्थे दाने जपे यज्ञे काष्ठे पाषाणके सदा शिवं पश्यति मूढात्मा शिवो देहे प्रतिष्ठिते। खण्ड पंचम। पर्वताग्रे नदीतीरे बिल्वमूले वनेऽथवा मनोरमे शुचौ मठं कृत्वा समाहितः आरभ्य चासनं पश्चात् प्राङ्मुखोदं मुखोऽपि वा समग्रीवस्त्रः कायः संवृतास्यः सुनिश्चलः। नासाग्रे ससहृद्बिम्बे बिन्दुमध्ये तुरीयकं स्रवन्तममृतं पश्यन् नेत्राभ्यां सुसमाहितः। नादाभिव्यक्तिरित्येतच् चिह्नं तत्सिद्धिसूचकम्। जाबालोपनिषद् द्वितीयाध्याय। अथ हैनमत्रिः पप्रच्छ याज्ञवल्क्यं य एषोऽनन्तो व्यक्त आत्मा तं कथमहं विजानीयामीति। स होवाच याज्ञवल्क्यः स विमुक्त उपास्यो य एषोऽनन्तो व्यक्तात्मा सो विमुक्ते प्रतिष्ठित इति। सो विमुक्तः कस्मिन् प्रतिष्ठित इति। वर्णायां नास्यां च मध्ये प्रतिष्ठित इति। का वै वर्णा का च नास्यीति।
सर्वानिन्द्रियकृतान् दोषान् वारयतीति तेन वर्णा भवति। सर्वाणीन्द्रियकृतान् पापान् नाश्यतीति तेन नाशी भवतीति। कथमं चास्य स्थानं भवतीति भ्रुवोर्घ्राणस्य च यः संधिः स एष द्युर्लोकस्य परस्य च संधिर्भवतीति। एतद्वै संधिं संध्यां ब्रह्मविद् उपासत इति। गर्भोपनिषद कृष्णयजुर्वेद अथ नवमे मासि सर्वलक्षण ज्ञानकरण सम्पूर्णो भवति। पूर्वजातिं स्मरति शुभाशुभं च कर्म विन्दति। श्रीमद्भागवत स्कंध दशम पूर्वार्ध। भगवानपि विश्वात्मा भक्ता नाम भयंकरः आविवेशांशभागेन मन आनतदुन्दुभेः स बिभ्रत् पौरुषं धाम भ्राजमान यथा रविः। दुरासदोति दुर्धर्षो भूतानां सम्बभूवः ततो जगन्मङ्गलमच्युतांसं समाहितं सूरसुतेन देवी। दधार सर्वात्मकमात्मभूतं काष्ठा यथानन्दकरं मनस्तः सा देवकी सर्वजगन्निवास निवासभूता नितरां नरेजे। भोजेन्द्रगेहेऽग्निशिखे वरुद्धा सरस्वती ज्ञानखले यथा सती। निशिथे तमोद्भूते जायमाने जनार्दने देवक्यां देवरूपिण्यां विष्णुः सर्वगुहाश्रयः। आविरासीद् यथा प्राच्यां दिसिन्दुरिव पुष्कलः। स्कन्द दशम उत्तरार्ध। ब्राह्मे मुहूर्ते उत्थाय वार्युपस्पृश्य माधवः दध्यौ प्रसन्नकर्ण आत्मानं तमसः परं। स्कन्द एकादश अध्याय चतुर्दश। उद्धव उवाच यथा त्वामरविन्दाक्ष यादृशं वा यदात्मकं ध्यायेन् मुमुक्षुरे तन्मे ध्यानं त्वं वक्तुमर्हसि। श्रीभगवानुवाच समासनासीनः समकायो यथा सुखं हस्ताभूत संग आदाय स्वनासाग्रकृते क्षणः हृदयाविच्छिन्नमोङ्कारं घण्टानादं विस्वर्णवत् प्राणेनोदीर्यत त्राथ पुनः संवेशयेत् स्वरम्। इन्द्रियाणीन्द्रियार्थेभ्यो मनसा कृष्य तन्मनः बुद्ध्या सार्थिनाधीरः प्रणयन्मयि सर्वतः। तत्सर्वव्यापकं चित्तमाकृष्यैकत्र धारयेत् नान्यानि चिन्तयेद् भूयः सुस्मितं भावयन्मुखम्। तत्र लब्धपदं चित्तमाकृष्य व्योमनि धारयेत् तच्च त्यक्त्वा मदारोह न किञ्चिदपि चिन्तयेत्। एवं समाहित मतिर्मामेवात्मानमात्मनि विचष्टे मयि सर्वात्मन् ज्योतिर्ज्योतिषीसंयुतं। ध्याने नित्यं सुतीव्रेण युञ्जतो योगिनो मनः संयास्यत्यासु निर्वाणं द्रव्यज्ञानं क्रियाभ्रमः। शब्द ब्रह्म सुदुर्बोधं प्राणेन्द्रियमनोमनम् अनन्तपारं गम्भीर दुर्विगाह्यं समुद्रवत् मयोपबृह्णितं भुम्ना ब्रह्मणानन्दशक्तिना भूतेषु घोषरूपेण विशेषूर्णेव लक्ष्यते। यथोर्णनाभिर्हृदया दुर्णामुद्वमते मुखात् आकाशाद् घोषवान् प्राणो मनसा स्पर्शरूपिणा। शिवसंहिता। नासनं सिद्ध सदृशं न कुम्भक सदृशं बलं न खेचरी समा मुद्रा न नाद सदृशो लयः। यः करोति सदा ध्यानमज्ञापद्मश्च गोपितं पूर्वजन्म कृतं कर्म विनश्येद विरोधतः। इह स्थितः सदा योगी ध्यानं कुर्यान्निरन्तरं तदा करोति प्रतिमां प्रतिजापमनर्थवत्। यानि यानि हि प्रोक्तानि पंचपद्मे फलानि वै तानि सर्वाणि सूत्रामेतज्ज्ञानाद् भवन्ति। शिरः कपाले रुद्राक्षं विवरं चिन्तयेद् यदा तदा ज्योतिः प्रकाशः स्याद् विद्युत्पुञ्जसमप्रभा। एतच्चिन्तनमात्रेण पापानां संशयो भवेत् दुराचारोऽपि पुरुषो लभते परमं पदम्। ज्ञानसंकलिनी तंत्र।
देहस्थाः सर्वविद्याश्च देहस्थाः सर्वदेवताः देहस्थाः सर्वतीर्थानि गुरुवाक्येन लभ्यते। ईडा भगवती गंगा पिंगला यमुना नदी ईडा पिंगलयोर्मध्ये सुषुम्ना च सरस्वती त्रिवेणैः संगमो यत्र तीर्थराजः स उच्यते तत्र स्नानं प्रकुर्वीत सर्वपापैः प्रमुच्यते। आकाशात् जायते वायुरुत्पद्यते रविः रविरुत्पद्यते तोयं तोयादुत्पद्यते मही मही विलीयते तोये तोयं विलीयते रवो रविर्विलीयते वायो वायुर्विलीयते तुखे। ब्रह्माण्डलक्षं सर्वदेहमध्ये व्यवस्थितं सकारश्च विनश्यति निराकारो न नश्यति निराकारं मनोऽस्य निराकारसमो भवेत् तस्मात् सर्वप्रयत्नेन सकारासु परित्यजेत्। न वेदं वेदमित्याहुर्वेदो ब्रह्म सनातनं ब्रह्म विद्यारतो यस्तु स्वविप्रो वेदपारगः उच्छिष्टं सर्वशास्त्राणि सर्वविद्यामुखे मुखे नोच्छिष्टं ब्रह्मणो ज्ञानमव्यक्तं चेतनामयं न तपस्तपैत्याहुर्ब्रह्मचर्यं तपोत्तमम् ऊर्ध्वरेता भवेद्यस्तु स्वदेवो नातु मानुषः न ध्यानं ध्यानमित्याहुर्ध्यानं शून्यगतं मनः तस्य ध्यानप्रसादेन सौख्यं मोक्षं न संशयः। न होमं होममित्याहुः समाधौ तत्तु भूयते ब्रह्माग्नौ हूयते प्राणं होमकर्म तदुच्यते। यावद्वर्णं कुलं सर्वं तावज्ज्ञानं न जायते ब्रह्मज्ञानं पदं ज्ञात्वा सर्ववर्णविवर्जितः मनोवाक्यं तथा कर्म तृतीयं यत्र लीयते विना स्वप्नं यथा निद्रा ब्रह्मज्ञानं तदुच्यते। श्लोकार्धं तु प्रवक्ष्यामि यदुक्तं तत्त्वदर्शिभिः सर्वचिन्तापरित्यागो निश्चिन्तो योग उच्यते। निमिषं निमिषार्धं वा समाधिमधिगच्छति शतजन्मार्जितं पापं तत्क्षणादेव नश्यति। चलचित्ते वसेत् शक्तिः स्थिरचित्ते वसेत् शिवः स्थिरचित्तो भवेद्देवी सदेहस्थोऽपि सिद्ध्यति। हृदि प्राणः स्थितो वायु प्रपानो गुदसंस्थितः समानो नाभिदेशे तो उदानः कण्ठमाश्रितः व्यानः सर्वगतो देहे सर्वगात्रेषु संस्थितः नाग ऊर्ध्व गतो वायुः कूर्मस्तीर्थानि संस्थितः क्रीकरः क्षोभिते चैव देवदत्तोऽपि जृम्भणे धनञ्जयो नादघोषे निविश्ये चैव साम्यति। अकारः सात्विको ज्ञेयो उकारो राजसः स्मृतः मकारस्तामसः प्रोक्तस् त्रिभिः प्रकृतिरुच्यते। अक्षरा प्रकृतिः प्रोक्ता अक्षरः स्वयमीश्वरः ईश्वरान् निर्गता सा हि प्रकृतिर्गुणबन्धना सा मायापालिनी शक्तिः सृष्टिसंहारकारिणी अविद्यामोहिनी या सा शब्दरूपा यशस्विनी। बृहत्तन्त्रसार ज्ञानान् मोक्षमवाप्नोति तस्मात् ज्ञानं परात्परम् अतो यो ज्ञानदाने हि न क्षमस्तं त्यजेत् गुरुम्। ब्रह्मांड पुराणोत्तर गीता अध्याय प्रथम श्री भगवानुवाच कूटद्वय विनिर्मुक्तो वायुर्यत्र विलीयते तत्र संस्थं मनः कृत्वा तं ध्यायेत् पार्थ ईश्वरम् अमात्रं शब्दरहितं स्वरव्यञ्जनवर्जितं बिन्दुनादकलातीतं यस्तं वेद स वेदवित् ग्रन्थमभ्यस्य मेधावी ज्ञानविज्ञानतत्परः फलालमिव धान्यार्थी त्यजेत् ग्रन्थमशेषतः अनाहतस्य शब्दस्य कस्य शब्दस्य यो ध्वनिः ध्वनिरन्तर्गतं ज्योतिरन्तर्गतं मनः तन्मनोविलयं याति तद्विष्णोः परमं पदम्। ओङ्कारध्वनिनादेन वायुः संहरणान्तिकं निरालम्बं समुद्दिश्य यत्र नादो लयं गतः अघोषमव्यञ्जनमस्वरं च आतालुकण्ठोष्टमनासिकं च अरेपजातं परमोष्मवर्जितं तदक्षरं न झरते कदाचित्
नवच्छिद्रान् विदादेहाः स्नुवत्तेजालिका इव नैव ब्रह्म न शुद्धं स्यात् पुमान् ब्रह्म न विन्दति। उत्तरगीताध्याय 2 मुहूर्तमपि यो गच्छेन्नासाग्रे मनसा सह सर्वं तरति पापानां तस्य जन्म शतार्जितम्। तपेद वर्ष सहस्राणि एकपादस्थितो नरः एकस्य ध्यानयोगस्य कलाङ्नारन्ति षोडशीं ब्रह्महत्या सहस्राणि ऋणहत्या शतानि च एतानि ध्यानयोगश्च दहत्याग्निरिवेन्दनम् आहार निद्रा भयमैथुनै च सामान्यमेतत् पशुभिर्नराणां ज्ञानं नराणामधिकं विशेषो ज्ञानेन हीनः पशुभिः समानः। अध्याय 3 तीर्थानि तोयरूपाणि देवान् पाषाण मृन्मयान् योगिनो न प्रपद्यन्ते आत्मध्यानपरायणाः। अग्निर्देवो द्विजातीनां मुनीनां हृदि दैवतं प्रतिमा स्वल्पबुद्धीनां सर्वत्र समदर्शिनां निमिषं निमिषार्धं वा प्राणिनोऽध्यात्मचिन्तकाः क्रतुकोटिसहस्राणां ध्यानमेको विशिष्यते। दुर्गा सप्तशती अध्याय 4 शब्दात्मिका सुविमलर्घ्यजुषान्निधान मुद्गीतरम्य पदपाठवतां च साम्नां देवी त्रयी भगवती भवभावनाय वार्ता च सर्वजगतां परमार्तिहन्त्री। टीका चत्वारि शृङ्गोत्रयो यस्य पादा द्वे शीर्षे सप्तहस्तासो यस्य त्रिधा बद्धो वृषभोरवीति महो देवो मर्त्यं आविवेश। अनादिनिधनं ब्रह्म शब्दतत्त्वं यदक्षरं विवर्ततेऽर्थभावेन प्रक्रिया जगतो यतः। महाभारत आत्मक्षेत्रज्ञ इत्युक्तः संयुक्तः प्राकृतैर्गुणैः तैरेव तु विनिर्मुक्तः परमात्मेत्युदाहृतः। ऐश्वर्यस्य समग्रस्य धर्मस्य यशसः श्रियः ज्ञानवैराग्योश्चैव षण्णाम भग इति ऋणाम्। वसनात् सर्वभूतानां वासुत्वाद्देवयोनितः वासुदेवस्ततो वेद्यो बृहत्वाद् विष्णुरुच्यते। रामं दाशरथिं चैव मृतं सृञ्जय सुश्रुम योऽन्वकम्पतो वै नित्यं प्रजाः पुत्राणि वौरसान् गुरोरप्यवलिप्तस्य कार्याकार्यमजानतः उत्पत्तः प्रतिपन्नस्य परित्यागो विधीयते। शूद्रे चैदद्भवेत् लक्ष्यं द्विजे तच्च न विद्यते न वै शूद्रो भवेत् शूद्रो ब्राह्मणो न च ब्राह्मणः। कुर्याद् परिचयं योगे त्रैकाल्ये नियतो मुनिः गिरिशृङ्गे तथा चैत्ये वृक्षाग्रेषु च योजयेत्। संयम्येन्द्रियग्रामं कोष्ठे भाण्डमना इव एकाग्रं चिन्तयेत् नित्यं योगान्नोद्वेजयेन् मनः। येनोपायेन शक्येत संनियन्तुं चलं मनः तं च युक्तो निःसेवेत न चैव विचलेत् ततः। अपि वर्णावकृष्टस्तु नारी वा धर्मकाङ्क्षिणी तावप्येतेन मार्गेण गच्छेतां परमां गतिम्। अध्याय 18+30 प्राप्य ज्ञानं ब्रह्मणात् क्षत्रियाद् वा वैश्याच् शूद्रादपि नीचादवीक्षणम् श्रद्धातव्यं श्रद्धानेन नित्यं न श्रद्धिनं जन्म मृत्यु विश्येताम्। मूसलपर्व ततः शरीरे रामस्य वासुदेवस्य चोभयोः अन्विष्य दाहयामास पुरुषैराप्तकारिभिः। अर्जुन उवाच यः स मेघवपुः श्रीमान् बृहत्पङ्कजलोचनः स कृष्णः सह रामेण त्यक्त्वा देहं दिवं गतः। स्वर्गारोहण पर्व अध्याय 3 तेन त्वमेवं गमितो मया श्रेयोऽर्थिना नृप व्याजेन हि त्वया द्रोण उपचीर्णः सुतं प्रति व्याजेनैव ततो राजन् दर्शितो नरकस्तव यथैव त्वं तथा भीमस् तथा पार्थो यमो तथा द्रौपदी च तथा कृष्णा व्याजेन नरकं गताः आगच्छ नरशार्दूल मुक्तास्ते चैव कल्मषात्।
वसुभिः सहितं पश्य भीष्मं शान्तनवं नृपं वसुनेव महातेजा भीष्मः प्राप महाद्युतिः अनन्तो भगवान् देवः प्रविवेश रसातलं यः स नारायणो नाम देवदेवः सनातनं तस्यांशो वासुदेवस्तु कर्मणोऽन्ते विवेशः। पद्मपुराणाङ्क तपः कृते प्रशंसन्ति त्रेतायां ज्ञानकर्म च द्वापरे यज्ञमेवाहुर्दानमेकं कलौ युगे सर्वेषामेव दानानामिदमेवैकमुत्तमम् अभयं सर्वभूतानां नास्ति दानमतः परं चराचराणां भूतानामभयं यः प्रयच्छति स सर्वभयसन्त्यक्तः परं ब्रह्माधिगच्छति नास्त्यहिंसा समं दानं नास्त्यहिंसा समं तपः यथा हस्ति पदे ह्यन्यत् पदं सर्वपलीयते सर्वे धर्मास्तथा व्याघ्र प्रतीयन्ते ह्यहिंसया। स्कंद पुराण गौड़ी माधवी तथा पौष्टकी विजया यथा षडेता मदिरा प्रोक्ता वर्जनीया मुमुक्षुभिः मनुस्मृति अध्याय द्वितीय यथा खनन खन्नित्रेण नरो वार्यधिगच्छति तथा गुरुगतां विद्यां शुश्रूषुरधिगच्छति एकाकी चिन्तयन् नित्यं विविक्ते हितमात्मनः एकाकी चिन्तयानो हि परं श्रेयोऽधिगच्छति न कृत्वा प्राणिनां हिंसा मांसमुत्पद्यते क्वचित् न च प्राणिवधः स्वर्ग्यस्तस्मान् मांसं विवर्जयेत् अनुमन्ता विशसिता निहन्ता क्रय विक्रयी संस्कर्ता चोपहर्ता च खादकश्चेति घातकः स्वमासं प्रमासेन यो वर्धयितुमिच्छति अनभ्यर्च्यं पितॄन् देवांस्ततोऽन्यो नास्त्य पुण्यकृत् मास भक्षयिता मुत्र अस्य मासमिहात्म्यहम् एतान् मासस्य मांसत्वं प्रवदन्ति मनीषिणः न मासभक्षणे दोषो न मध्ये न च मैथुने प्रवृत्तिरेषा भूतानां निवृत्तिस्तु महाफला वेदाभ्यासस्तपो ज्ञानमिन्द्रियाणां च संयमः अहिंसा गुरुसेवा च निःश्रेयस्करं परम् सर्वेषामपि चैतेषां शुभानामिह कर्मणां किञ्चित् श्रेयस्करतरं कर्मोक्तं पुरुषं प्रति सर्वेषामपि चैतेषामात्मज्ञानं परं स्मृतं तद्ध्याग्रयं सर्वविद्यानां प्राप्यते ह्यमृतं ततः यः चामुत्र वा काम्यं प्रवृत्तं कर्म कीर्त्यते निष्कामं ज्ञानपूर्वं तु निवृत्तमुपदिश्यते प्रवृत्तं कर्म संसेव्य देवानामेति साम्यतां निवृत्तं सेवमानस्तु भूतान्यतीति पंचवय। ओम पूर्णमदः पूर्णमिदं पूर्णात् पूर्णमुदच्यते पूर्णस्य पूर्णमादाय पूर्णमेवावशिष्यते। ओम शान्तिः शान्तिः शान्तिः।